వెల్కమ్ టు ఈపీజీ పాఠశాల. ఈపీజీ పాఠశాలాయాः कृते सर्वेभ्यः हार्दं स्वागतं व्याहरामः. मम नाम जे रामकृष्णः इति तिरुपतिस्थराष्ट्रीयसंस्कृतविद्यापीठस्य व्याकरणविभागे आचार्योऽस्मि. सम्प्रति वैयाकरणसिद्धान्तलघुमञ्जूषां समाश्रित्य यत् पञ्चदशं पत्रं वर्तते तत्र षष्ठ्यर्थविचारे पाठः प्रचलति. अद्यतनः पाठः अस्ति संयोगो न सम्बन्धः तथा विशेष्यवाचकात् षष्ठी प्रवर्तते न वा इति विचारम् आश्रित्य पाठः प्रचलिष्यति. अस्य पाठस्य मुख्याः अंशाः सन्ति यथा प्रस्तावना, उपोद्घातः, संयोगस्य सम्बन्धत्व निराकरणं, तत्र भाष्यप्रामाण्यं, विशेष्यवाचकात् षष्ठी वारणं, तत्र वाक्यपदीयकार आशयः, पाठस्य सारः इत्येते पाठस्य मुख्याः अंशाः सन्ति. अतीते पाठे षष्ठीशेषे इति सूत्रेण विहितायाः षष्ठीविभक्तेः अर्थविचारः आरब्धः. स्वस्वामिभावादिः सम्बन्धः क्रियाकारकभावश्च षष्ठ्यर्थः इति तत्र निरूपितम्. ज्ञोविदर्थस्य करणे अधिगर्थदयेषां कर्मणि इत्यादि सूत्रविहितायाः षष्ठ्याः सम्बन्धत्वेन क्रियाकारकभावः अर्थः. सम्बन्धत्वेनैव षष्ठ्यर्थता न तु विशिष्या इति गदाधरभट्टाचार्याणां मतं प्रस्तुतं. तेषां मते चैत्रस्य हस्तः इत्यादिषु स्थलेषु सम्बन्धत्वेनैव षष्ठ्यर्थः प्रतीयते, विशिष्य अर्थस्तु न प्रतीयते इति नागेशोपाध्यायः गदाधरभट्टाचार्याणां मतं निराकर्षुः. ततः प्राचीनमते सम्बन्धः क्रियाकारकभावमूलक एव इति सिद्धान्तः. स एव सिद्धान्तः नागेशोपाध्यायेनापि समाश्रितः. अन्ते पर्वतस्य वृक्षाः इति प्रयोगः न भवति, पर्वते वृक्षाः इत्येव भवति इत्येवमाद्याः अंशाः अतीते पाठे प्रस्तुताः. सम्प्रति एतत् पाठे विचार्यमाणानाम् अंशानां स्थूलतः उपोद्घातरूपेण प्रस्तावना क्रियते. अस्मिन् पाठेपि प्राचीनमतमेव अनुवर्तते. नाम अतीते पाठे षष्ठ्यर्थविचारे प्राचीनानाम् आशयः प्रदर्शितः. तेषाम् आशयः तावता न सम्पूर्णः. अस्मिन्नपि पाठे तेषां प्राचीनानां मतम् अनुवर्तते. संयोगः सम्बन्धः इति नैयायिकादीनां मते. संयोगस्तु न सम्बन्धः, सः सांसर्गिकतया न कदापि भासते इत्यंशः. राज्ञः पुरुषः इत्यत्र विशेषणवाचकात् राजशब्दादेव षष्ठीविभक्तिर्भवति, न तु विशेष्यवाचकात् पुरुषशब्दात् इति विचारः. अतः विशेषणवाचकात् या षष्ठीविभक्तिः प्रवृत्ता सैव पुरुषगतसम्बन्धं बोधयति इति हेतोः. नाम एकया एव षष्ठ्या उभयनिष्ठः सम्बन्धः प्रतीयते इति हेतोः पुरुषशब्दात् पुनः षष्ठ्याः आवश्यकता नास्ति इत्येवमाद्याः अंशाः अस्मिन् पाठे प्रस्तोष्यन्ते. पूर्वतने पाठे सम्बन्धस्य विषये, नाम षष्ठ्यर्थः यः सम्बन्धः तत्र प्राचीनानां यन्मतं तदत्रापि पाठे अनुवर्तते. किञ्च
संयोगो न संबंधः संबंधस्य पदार्थयोजना मात्र हेतुत्वात् संयोगस्य स्वतः पदार्थत्वात् सांसर्गिक विषयतया तस्य अभावात् च संबंधश्च षष्ठ्यादिभिरेव उच्यते संबंधपदेनापि सांसर्गिक विषयता वत्वेन नोच्यते इति संबंधः सर्वथा पद अगम्यः इति मूलपङ्क्तयः तासां विवरणं दीयते। पर्वतस्य वृक्षाः इत्यत्र संयोगः संबंधः इति नैयायिकैः प्रतिपादितम्। नाम संयोगरूपं सम्बन्धमादाय तत्र पर्वतशब्दः षष्ठीविभक्तिः प्रवर्तते इति। यथा राज्ञः पुरुष इत्यत्र स्वस्वामिभावरूपं सम्बन्धम् आश्रित्य राजशब्दः षष्ठीविभक्तिः तद्वत् पर्वतस्य वृक्षाः इत्यादौ संयोगं सम्बन्धत्वेन समाश्रित्य षष्ठीविभक्तिः प्रवर्तते इति तैः उक्तम्। किन्तु संयोगः न संबंधः, संयोगः न कदापि संबंधः भवितुमर्हति। यथा अवयवायुभावः जन्यजनकभावः दाम्पत्यरूपसम्बन्धः इत्येवमाद्याः सम्बन्धाः भवन्ति तद्वत् संयोगः सम्बन्धः नैव भवति। कुतः इत्युक्ते किं नाम सम्बन्धत्वम् इति आदौ आलोचनीयम्। पदार्थयोजना मात्र हेतुत्वं सम्बन्धत्वम्। यथा राजा अस्ति, पुरुषश्च अस्ति, राजा अन्यः पुरुषश्च अन्यः, अनयोर्द्वयोः पदार्थयोः योजनायां यः हेतुः स एव सम्बन्धः। एवं सीतायाः पतिः, सीता अन्या, पतिश्च अन्यः, अनयोः द्वयोः पदार्थयोः नाम सीता इति पदार्थस्य पतिः इति पदार्थस्य च योजनायां यः हेतुः भवति सः सम्बन्धः। यथा दाम्पत्यम्, एतावत् किं नाम सम्बन्धत्वमिति आदौ योचनीयम्। पदार्थयोजना मात्र हेतुत्वं सम्बन्धत्वम्। द्रव्यादिवत् अयं संयोगः पदार्थ एव भवति न तु सम्बन्धः। द्रव्य गुण कर्म सामान्य विशेष समवाय भावः सप्तपदार्थाः इत्युक्तम्। तत्र संयोगः नाम द्रव्यादिषु अन्तर्भवति। अत एव काणादैः रूपादिषु गुणेषु संयोगः पठितः। द्रव्य गुण इत्युक्ते नाम अयमपि कश्चन पदार्थो भवति। यथा द्रव्यं पदार्थः एवं संयोगः पदार्थः। कीदृशोऽयं पदार्थः इत्युक्ते गुणेषु अयम् अन्तर्भूतः संयोगः। इति हेतुना रूप रस गंध स्पर्श इत्यादिषु संयोगोऽप्यस्ति इति हेतोः अयं गुणेषु अन्तर्भूतः। गुणो नाम पदार्थः भवति। अत्र प्रश्नः, भोः समवायः अपि पदार्थ एव। द्रव्य गुण कर्म सामान्य विशेष समवाय अभावः। अतः समवायः अपि स्वतः पदार्थ एव। किन्तु पदार्थः सन् सः सम्बन्धोऽपि भवति। पदार्थः नास्ति शङ्का, किन्तु पदार्थः सन् सम्बन्धोऽपि भवति। तद्वत् भौदुक्तरीत्या संयोगः पदार्थ एव नाम रूपादिषु अन्तर्भूतः। किन्तु पदार्थः सन् अयं संयोगः सम्बन्धोऽपि भवतु। का क्षतिः? यथा समवायस्य विषये तथा वर्तते। यथा समवायः पदार्थः सन् सम्बन्धः तद्रीत्या संयोगो पदार्थः सन् सम्बन्धो भवतु इति चेत् समाधानम् उच्यते। घटादिपदानां घटघटत्वयोः समवाये शक्तिः। अयं घटः इत्युक्ते तत्र
ద్రవ్యం ప్రతీయతే ఘటాక్షం ద్రవ్యం తద్గతో ధర్మశ్చ ప్రతీయతే. ద్రవ్యస్య ఘటత్వస్య చ సంబంధः కः इत्युक्ते సమవాయ సంబంధ ఇది ఘటాదిపదానాం ఘటఘటత్వయోః సమవాయే శక్తిः వర్తతే. కింటు సాంసర్గికతయా సహ భాసతే. యः సమవాయः अस्ति సూక్ష్మవిలోక్యతాం సహ సాంసర్గికతయా భాసతే. సంయోగస్తు సాంసర్గికతయా న భాసతే. కించ సంబంధः షష్ఠ్యా బోధ్యతే. ఏవం అంతరాంతరేణ యుక్తే ఇత్యాదిభిः సూత్రైः యాः ద్వితీయాదయः ఉపపదవిభక్తయः ఉక్తాः అంతరేణ వా హరిన్న సుఖం అంతరా త్వామాం హరిః ఇత్యాదిషు అతః తయా ఉపపదవిభక్త్యా సంబంధో బోధ్యతే. ఏతావత్ సంబంధः కథం బోధ్యతే ఇత్యుక్తే ద్వయీ గతిः. షష్ఠీశేషైతి సూత్రేణ విహితయా షష్ఠ్యా సంబంధో బోధ్యతే. ఏవం అంతరాంతరేణ యుక్తే సహయుక్తే అప్రధానే ఇత్యాదిభిः ఉపపదవిభక్తిభిశ్చ సంబంధः భాసతే. సంయోగస్తు న కదాపి షష్ఠ్యాదిభిः తయా విషయతయా ఉచ్యతే. ఇమౌ సంయుక్తౌ ఇత్యేవ తత్ర వ్యవహారః. తత్ర సంబంధౌ వ్యవహారస్తు ఉభయాశ్రితత్వరూప సంబంధ ధర్మవత్వాత్ గౌణః. అత ఏవ మతుప్ సూత్రే వృక్షవాన్ పర్వతః ఇత్యాద్యర్థం సప్తం యుపాదానం. గోమాన్ దేవదత్తః ఇత్యాద్యర్థం షష్ఠ్యుపాదానం ఇది భాష్యే స్పష్టం ఇది. అత్ర నాగేశోపాధ్యాయస్య ఆశయः ఏవమస్తి. సంయోగः న కదాపి సాంసర్గిక విషయతయా అభిధీయతే. కుతః ఇత్యుక్తే ఇమౌ ఘటపటౌ సంయుక్తౌ ఇత్యేవ తత్ర వ్యవహారः భవతి. తావదేవ నామ సాంసర్గిక విషయతయా సంయోగः తత్ర న భాసతే. సర్వత్ర శాస్త్రే సంయోగः సంబంధత్వేన వ్యవహ్రియతే. ఇది పునః ప్రశ్నः ఆయాతి. భోः భవతాదుచ్యతే సంయోగः సంబంధः న इति, किन्तु सर्वत्रापि संयोगसम्बन्धेन इमौ द्वौ घटपटौ संयुक्तौ इति तत्र कथम् इत्युक्ते सः व्यवहारः गौणः. नाम इमौ घटपटौ संयुक्तौ इति यो व्यवहारः वर्तते अयं व्यवहारः गौणः. अस्य सम्बन्धत्व अभावे नाम इदानीं क्रमेण संयोगः सम्बन्धः भवितुं नार्हति इत्यत्र क्रमेण कानिचन प्रमाणानि प्रदर्श्यन्ते. श्रीमता नागेशोपाध्यायेन तत्र आद्यं प्रमाणं भवति मतुसूत्रस्थं भाष्यं. तद्यथा तदस्यास्त्यस्मिन्निति मतु इति मतु प्रत्ययविधायकं सूत्रं तद्धितप्रकरणे पठितं. यथा धनम् अस्य अस्ति इति धनवान्, बुद्धिः अस्य अस्ति इति बुद्धिमान् इति. अत्र सूत्रं जागृतया पश्यन्तु. तदस्यास्त्यस्मिन् इति मतुपु अस्य अस्ति अस्मिन् अस्ति इति. अत्र प्रश्नः किमर्थम् इमौ अर्थौ उभौ निर्दिश्येते. अस्य अस्मिन् इति उभयं किमर्थम्? एकेनैव पर्याप्तम्. अस्य इति भवतु अस्मिन् इति वा भवतु. सः पृच्छति न यत् यस्य भवति तस्मिन्नपि तद् भवति, यच्च यस्मिन् भवति तत् तस्यापि किं न भवति वा इति. नाम यस्य यत् भवति तत् तस्मिन् भवत्येव. एवं यच्च यस्मिन् भवति तत् तस्य भवत्येव इति. अनया रीत्या किं जातम् इत्युक्ते यस्य इत्युक्ते यस्मिन् इत्यर्थे एव आयाति. यस्मिन् इत्युक्ते यस्य इत्यर्थे एव स्वतः आयाति. अतः अस्मिन् सूत्रे अस्य
इति पदं वा भवतु, अस्मिन् इति वा भवतु, उभयोः का आवश्यकता? उभयोः मध्ये अन्यतरेणापि अभीष्टः अर्थः सिद्ध्यत्येव, उभयं किमर्थम् इति। तत्र समाधानमुक्तं, भोः नैतयोः आवश्यकः समावेशः। भवता किमुक्तं, यत् यस्य भवति तत् तस्मिन् भवति, यत् यस्मिन् भवति तत् तस्य भवति इत्येवं रीत्या उभयत्रापि समावेशः भवति इति। न, एतयोः आवश्यकः समावेशः नैव भवति। भवन्ति हि तत्र सम्यक् उदाहरणं प्रदर्शितं, देवदत्तस्य गावः भवन्ति, न च ताः गावः तस्मिन् आधृताः भवन्ति। भोः भवता किमुक्तं, यत्तु यस्य भवति तत् तस्मिन् भवति इति। इदानीं यत् नाम गावः, यस्य भवन्ति देवदत्तस्य भवन्ति, ताः गावः तस्मिन् नाम देवदत्तेन भवन्ति। एवं भवन्ति च पर्वते वृक्षाः, न च ते तस्य भवन्ति। इदानीं पर्वते वृक्षाः भवन्ति, यस्मिन् पर्वते ये भवन्ति वृक्षाः भवन्ति, ते तस्य न भवन्ति, न च ते तस्य भवन्ति। तस्मात् अस्मिन् इति पदम् आवश्यकम्। एवमेव यदा सम्बन्धः सर्वकारकपूर्वकः न आधारपूर्वक एव, यथा देवदत्तस्य गावः इति प्रयोगः, अत्र क्रय प्रतिग्रहादिक्रिया विषये कर्तृत्वकर्मत्वपूर्वकः स्वस्वामिभावादि सम्बन्धः। यतः पूर्वमुक्तं, राज्ञः पुरुषः इत्युक्ते राजा कर्ता भवति, पुरुषः सम्प्रदानं भवति, दानक्रिया तत्र भवति, उभयोः मध्ये निःसरयिणी इव दानक्रिया भवति। तद्रीत्या देवदत्तस्य गावः इत्यत्रापि दानाक्रिया भवन्ति। यथा सम्प्रति क्रियाद्वयं पश्यामः, नाम देवदत्तस्य गावः इत्युक्ते क्रयणक्रिया तत्र सम्भाव्यते। नाम देवदत्तस्य याः गावः सन्ति तासां गवां क्रयणम् इति, अथवा प्रतिग्रहक्रिया वा इत्येवं रीत्या क्रयणक्रिया वा प्रतिग्रहादिक्रिया वा तत्र भवति। तादृशक्रियाविषये कर्तृत्वकर्मत्वपूर्वकः स्वस्वामिभावादिसम्बन्धः तत्र प्रतीयते। तदा सप्तम्युपादाने कारकान्तरपूर्वकसम्बन्ध अग्रहणात्, नाम षष्ठी विभक्तिः यत्र क्रियते तत्र कर्तृत्वकर्मत्वपूर्वकः स्वस्वाभावादिसम्बन्धः प्रतीयते। यदा सप्तमी उपादीयते तदानीं कारकान्तरपूर्वकसम्बन्ध अग्रहणात् तत्र अस्य इति षष्ठ्यर्थोऽपि उपपादनीयः। एतावता पूर्वपक्षिणः यः प्रश्नः आसीत्, अस्य अस्मिन् इति उभयं किमर्थं निर्दिश्यते इति, तत्र समाधानमुक्तम्। अस्मिन् इत्यस्याप्यावश्यकता अस्ति, अस्य इत्यस्याप्यावश्यकता अस्ति इत्युक्तम्। तथा षष्ठ्यर्थमात्रनिर्देशे यत्र अधिकरणं शेषसम्बन्धनिमित्तसम्बन्धत्वेन अविवक्षितं वृक्षाः अस्मिन् पर्वते सन्ति इति प्रत्ययः नाम ज्ञानं तत्र न स्यात्, न हि अत्र क्रियाकारपूर्वकः शेषसम्बन्धो दृश्यते। वृक्षैः पर्वतस्य अनारम्भात् न अवयवावयवभावः, अतः उभयोपादानं, नाम क्रियाकारकपूर्वकः कश्चन सम्बन्धः अस्ति चेदेव तत्र षष्ठी। यत्र तु तन्नास्ति, यथा वृक्षस्य पर्वताः इति वक्तुं न शक्यते। कुतः इत्युक्ते वृक्षैः पर्वतस्य अनारम्भात्। अवयवाविभावः इत्युक्ते देवदत्तस्य हस्तः, चैत्रस्य पाणिः
इत्येवमादिषु अवयवैभवः यथा वर्तते तद्रीत्या वृक्षस्य पर्वताः इत्युक्ते पर्वतस्य वृक्षैः आरम्भः नास्ति इति हेतोः अवयवैभवः नास्ति, अतः उभयोपादानम् अस्य इत्यपि वक्तव्यम्। इदानीम् उच्यते यदि संयोगः सम्बन्धः तर्हि वृक्षपर्वतयोरपि, जागृते श्रूयतां, वृक्षपर्वतयोरपि संयोगाख्यस्य सत्त्वेन तत्रापि अस्य अस्ति इत्यर्थे एव प्रत्ययः सिद्ध एव। तथा च अस्मिन् इति पदं व्यर्थं स्यात्। कुत्र? तदस्यास्त्यस्मिन् इति मतुं किञ्चित् सूक्ष्मतया विलोक्यतां। यदि संयोगोऽपि सम्बन्धः तर्हि अस्या इति षष्ठ्या सम्बन्धः प्रतीयते इति हेतोः वृक्षपर्वतयोः यः संयोगः सः तत्र प्रतीयते इति हेतोः पुनः अस्मिन् इति पदं व्यर्थमेव स्यात्। तत् सार्थक्यप्रदर्शनम् असङ्गतं च स्यात्। भाष्ये अस्मिन् इत्यस्य सार्थक्यं प्रदर्शितम्। यदि संयोगः सम्बन्धः अस्मिन् इति पदं व्यर्थमेव, तस्य सार्थक्यमपि प्रदर्शयितुं न शक्यते, किन्तु तस्य सार्थक्यं प्रदर्शितमिति हेतोः संयोगः सम्बन्धः भवितुं नार्हत्येव। षष्ठ्यर्थश्च सांसर्गिकविषयतया एव उच्यते। अत एव षष्ठीशेषे इति सूत्रे भाष्ये राज्ञः पुरुषः इत्यत्र राजा विशेषणं पुरुषो विशेष्यः इत्युक्तम्। अन्यथा संबंधं विशेष्यतया विशेषणतया वा ब्रूयात् इत्याहुः। अतीते पाठे प्राञ्चस्तु इत्यारब्धम्। आहुः इत्येतत् प्राचीनानां मतम् आशयः प्रदर्शितः। सम्प्रति षष्ठ्यर्थश्च सांसर्गिकविषयते उच्यते इत्यादयः याः पङ्क्तयः सन्ति सर्वदा सांसर्गिकविषयतया एव षष्ठ्यर्थो भासते इत्यत्र प्रमाणम्। आसां पङ्क्तीनां विवरणं दीयते। घटादिपदानां घटघटत्वयोः समवाये शक्तिः इति पूर्वमुक्तं, परन्तु सः समवायः सांसर्गिकविषयतया भासते इत्युक्तं प्राक्। अत्र प्रश्नः, अपदार्थः एव सांसर्गिकविषयतया भासते इति तान्त्रिकनियमविरुद्धमिदं। यतोहि तस्य प्रष्टुः अस्य कः इत्युक्ते समवायस्तु पदार्थः सप्तषु पदार्थेषु अन्तर्भूतः। सांसर्गिकविषयतया कः भासते इत्युक्ते अपदार्थ एव भासते, समवायस्तु पदार्थः। अतः अपदार्थ एव सांसर्गिकविषयतया भासते इति तान्त्रिकनियमविरुद्धमिदम्। अत्र पदार्थोऽपि सांसर्गिकविषयतया भासते चेत् समाधानम् उच्यते, भोः भवता उच्यते तान्त्रिकनियमविरुद्धम् इति। नाम तान्त्रिकाणां मतं तत्। किं मतम्? अपदार्थैव सांसर्गिकविषयतया भासते इति तान्त्रिकाणां मतं। वैयाकरणानां तु षष्ठ्यर्थः सांसर्गिकविषयतया एव भासते, पदार्थोऽपि सांसर्गिकविषयतया भासते इति। षष्ठीशेषे इति सूत्रस्थं भाष्यमत्रमानम्। एतावत्पर्यन्तं जाग्रते पश्यन्तु। तदस्यास्त्यस्मिन् इति मतुबिति सूत्रे अस्मिन् इति पदं व्यर्थं सत् किं ज्ञापयति इत्युक्ते संयोगः न सम्बन्धः इति बोधयति इति। तद्रीत्या प्रकृते षष्ठीशेषसूत्रस्थं भाष्यमपि कस्मिन् अंशे प्रमाणं भवति इत्युक्ते संयोगः सांसर्गिकविषयतया भासते इत्यत्र प्रमाणं भवति। तद्यथा षष्ठीशेषे इति चेत् विशेष्यस्य प्रतिषेधो वक्तव्यः। राज्ञः पुरुष इत्यत्र राजा विशेषणं पुरुषो विशेष्यः तत्र कारकप्रातिपदिकार्थव्यतिरिक्तेति कृत्वा प्रथमान् प्राप्नोति। तत्र षष्ठे स्यात् तस्याः प्रतिषेधो वक्तव्यः इति कस्मिंश्चित् सन्दर्भे उक्तम्। पुनः पङ्क्तिः जागृतया पश्यन्तु। भाष्यकाराणां पङ्क्तिः षष्ठीशेषे इति चेत् विशेष्यस्य प्रतिषेधो वक्तव्यः। नाम षष्ठीशेषे इति सूत्रेण
संबंधे अर्थे षष्ठी विभक्ति विधीयते राज्ञः पुरुषः इत्यत्र राजशब्दात् षष्ठी विभक्तिः विशेषणवाचकात् भवति किन्तु संबंधः दिष्ट इति हेतोः विशेष्यवाचकात् पुरुषशब्दादपि प्राप्नोति तस्य प्रतिषेधो वक्तव्यः। तत्र कारक प्रातिपदिकार्थ व्यतिरिक्तः इति कृत्वा प्रथमा न प्राप्नोति अत्र अंशद्वयं नाम राजनशब्दात् पुरुषशब्दात् प्रथमाविभक्तिर्विहिता किन्तु प्रथमा न प्राप्नोति कुतः कारक प्रातिपदिकार्थ व्यतिरिक्तो अर्थ शेषः प्रथमाविभक्तिः कस्मिन् अर्थे क्रियते प्रातिपदिकार्थे प्रथमा किन्तु अयं तु प्रातिपदिकार्थ व्यतिरिक्तः इति कृत्वा प्रथमाविभक्तिः न प्राप्नोति पुनः तत्रापि पुरुषशब्दादि षष्ठी विभक्तिरेव स्यात् तस्याः प्रतिषेधो वक्तव्यः नाम अस्माकम् इष्टः प्रयोगस्तु राज्ञः पुरुषः इति किन्तु राज्ञः पुरुषस्य इत्येवं रीत्या प्रयोगः प्राप्नोति नाम विशेषवाचकादपि षष्ठी विभक्तिः प्राप्नोति तस्याः प्रतिषेधो वक्तव्यः इति सन्दर्भे षष्ठ्यर्थस्य सांसर्गिकविषयतया एव भानम् इत्युक्तम्। नवीनानां मते संबंधस्य क्रियाकारकपूर्वकत्वं नास्ति पूर्वतने पाठे उक्तम्। प्राचीनानां मते एव सर्वोऽपि सम्बन्धः क्रियाकारकभावमूलकः। अत्र इदमेव भाष्यसम्मतं नाम सर्वोऽपि सम्बन्धः क्रियाकारकभावमूलक एव इत्यंश एव भाष्यसम्मतं प्राचीनानां मतमेव भाष्यसम्मतम्। इह तावत् पूर्वमिदमुक्तं राज्ञः पुरुष इति राजा कर्ता पुरुषः संप्रदानं वृक्षस्य शाखा इति वृक्षः शाखायाः अधिकरणम् इत्युक्तं। मातुः स्मरति कर्मत्वस्य अविवक्षया विशेषणभाव एव विशेषणभाव एव स्मरणं प्रति मातुः प्रतिपाद्यते इति प्राचीनमते संबन्धः स्पष्टः वर्तते नाम क्रियाकारकभावमूलक एव स्वस्वभावादः सम्बन्धः प्रतीयते। राज्ञः पुरुषः इत्यत्र स्वस्वामिभावः षष्ठ्यर्थः स च स्वत्वस्वामित्वसमूहरूपः यत्तु स्वामित्वं स्वत्वं वा षष्ठ्यर्थः इति तन्न तस्य एकमात्रवृत्तितया सम्बन्धत्वायोगात् सम्बन्धो हि सम्बन्धिभ्यां भिन्नः उभयसम्बन्धी न च तदपि एकमात्राश्रयतया परत्र निरूपकतया अस्त्येव इति वाच्यम्। निरूपकत्वस्य वृत्त्यनियामकत्वेन उभयत्र सम्बन्धत्वप्रतीत्यनापक्तेः उक्तञ्च हरिणा द्विष्ठोऽप्यसौ परार्थत्वात् गुणेषु व्यतिरिच्यते तत्राभिधीयमानश्च प्रधानेऽप्युपयुज्यते इति। अत्र स्वस्वामिभावः इति सम्बन्धः यः वर्तते अयं सम्बन्धः समूहात्मकः स्वत्वस्वामित्वसमूहात्मकः सम्बन्धः। नैयायिकैः किमुक्तं स्वामित्वं षष्ठ्यर्थः अथवा स्वत्वं वा षष्ठ्यर्थः इत्युक्तं तन्निराकरणार्थं नागेशोपाध्यायस्य अयं ग्रन्थः प्रवृत्तः। सम्बन्धः द्विष्ठः उभयसम्बन्धबोधाय पुरुषादपि षष्ठी कुतो न इति शङ्कितुः आशयः। समाधानोच्यते स्वस्वामिभावः स्वत्वस्वामित्वसमूहरूपः नाम अयं सम्बन्धः कुत्र वर्तते केवलं राज्ञि नास्ति केवलं पुरुषे नास्ति उभयनिष्ठः। अतः स्वत्वं स्वामित्वं वा षष्ठ्यर्थः इति नैयायिकाः यद्वदन्ति तत् वैयाकरणानां सम्मतं न। स्वामित्वं स्वामिमात्रवृत्ति स्वत्वं पुरुषमात्रवृत्ति स्वामित्वं राज्ञि एव वर्तते पुरुषे नास्ति स्वत्वं पुरुषे एव वर्तते राज्ञि नास्ति एकमात्रवृत्तित्वस्य सम्बन्धः नैव घटते। बहुवारम् उक्तं सम्बन्धो नाम द्विनिष्ठः इति। नैयायिकाः किं वदन्ति स्वामित्वं षष्ठ्यर्थः अथवा स्वत्वं षष्ठ्यर्थः इति। अरे सम्बन्धो नाम द्विष्ठः
భవదుక్తరీత్యా స్వామిత్వం రాజ్ఞి మాత్రం స్వత్వం పురుషమాత్ర వృత్తి అతః ఏకమాత్ర వృత్తిత్వస్య సంబంధః నైవ ఘటతే కించ సంబంధో నామ సంబంధిభ్యాం భిన్నః ఉభయ సంబంధీ చ అతః ఏకమాత్ర వృత్తిదుక్తం తత్ నాశ్రయితుం శక్యతే. అత్ర ప్రశ్నః భోః స్వామిత్వం రాజ్ఞి వర్తతే కేన సంబంధేన ఆశ్రయత సంబంధేన స్వామిత్వస్య ఆశ్రయః స్వామీ ఇతి. స్వత్వం పురుషే నిరూపకతా సంబంధేన వర్తతే అతః ఏకైకస్మిన్నేవ సంబంధత్వం ఘటతే ఏవ. किन्तु भवता किमुक्तं केवलं स्वामित्वं न सम्बन्धः केवलं स्वत्वं न सम्बन्धः इति. किन्तु निरूपकता सम्बन्धेन स्वत्वं पुरुषे वर्तते, आश्रयता सम्बन्धेन स्वामित्वं राज्ञि वर्तते. अतः एकैकस्मिन् सम्बन्धः घटते एव इति पुनः नैयायिकस्य प्रश्नः. तत्रोच्यते समाधानं भोः निरूपकत्वेन संबंधेन स्वत्वं पुरुषे वर्तते इति भवता उच्यते. निरूपकत्वं वृत्त्यनियामकम् इति नैयायिकानामपि सम्मतमेव इदम्. अतः नैयायिकोक्तं न युज्यते. स्वस्वामिभावादिः सम्बन्धः उभयनिष्ठः भवति. केवलं स्वामिनि स्वामित्वरूपः सम्बन्धः वर्तते, पुरुषे स्वत्वरूप संबंध वर्तते कथनं नैयायिकान् न युज्यते एव. किंच संबंधः दिष्टः इत्यत्र भर्तृहरिवचनमपि प्रमाणं. तद् यथा द्विष्ठोऽप्यसौ परार्थत्वात् गुणेषु व्यतिरिच्यते तत्राभिधीयमानश्च प्रधानेऽप्युपयुज्यते इति भर्तृहरेः कारिका. अत्र नैयायिकमत खंडन परः अयं श्लोकः. किंच प्रधानाद् षष्ठी न प्रवर्तते अप्रधानादेव षष्ठी भक्तिः प्रवर्तते इत्येतदर्थ प्रतिपादकश्च अयं श्लोकः. नाम अनेन श्लोकेन अंशद्वयं प्रतिपाद्यते. आद्यः अंशः नैयायिकानां मतस्य खण्डनं, द्वितीयः अंशः विशेषणवाचकादेव षष्ठी विभक्तिर्भवति न तु विशेष्यवाचकात् इति द्वितीयः अंशः. अत्र दिष्ठोऽप्यसौ परार्थत्वात् इति वर्तते. परार्थत्वात् इत्यत्र यः परशब्दः वर्तते परः नाम प्रधानभूतः इत्यर्थः. परार्थत्वात् इत्यत्र परः नाम प्रधानः अर्थः प्रयोजनं यस्य सः परार्थः. परार्थस्य भावः परार्थत्वं तदेव पारार्थ्यम् इति. एतावत् किं जातं बहुव्रीहि समास गर्भित तद्धितवृत्तिः अत्र परार्थत्वात् इत्यत्र. अत्र गुणानां च परार्थत्वात् इति मीमांसकानां न्यायः जागर्ति. नाम गुणाः ये ये सन्ति नाम यानि यानि विशेषणानि सन्ति तानि सर्वाण्यपि प्रधानं प्रति गच्छन्ति इति. तदेव अत्र कारिकया उच्यते. भेदे सति विशेषणतया विवक्षितस्य सम्बन्धं विना विशेषणत्वा असंभवेन तदाकांक्षितत्वात् तत्र संबंधो व्यतिरिच्यते उद्भूततया प्रतीयते इति तत्रैव षष्ठी. नाम दिष्ठोऽप्यसौ परार्थत्वात् इत्यादि कारिकायाः नागेशोपाध्यायेन व्याख्यानम् इत्थं कृतम्. भेदे सति विशेषणतया विवक्षितस्य संबंधं विना विशेषणत्वा असंभवेन तदाकांक्षितत्वात् संबंधो व्यतिरिच्यते नाम उद्भूततया प्रतीयते तत्रैव षष्ठी. विशेष्ये तु पदान्तर असमभिव्याहारे स्वार्थनिरूपित विशेष्यत्वेन भासमानत्वरूप स्वनिष्ठत्वादेव न विशेष्यतानियामक संबंधाकांक्षा. तत्र विशेषणे
शब्देन षष्ठ्यादिना अंशतः प्रतीयमानः प्रधानेऽपि उपयुज्यते तस्य द्विष्ठत्वस्वभावात् राजनिरूपतिविशेषतायाः राजाधिपतिसन्निधाने प्रतीयमानायाः उपकारको भवति इत्यर्थः। इत्येवं दिष्ठोऽप्यसौ परार्थत्वात् इत्यादि कारिकायाः अर्थः नागेशोपाध्यायेन उक्तः। एवं तस्य आशयः भेदे सति विशेषणविशेष्यभावस्य अनियततया विवक्षितस्य स्वस्वामिभावं विना संबन्धे सति एकस्य विशेषणत्वम् अन्यस्य विशेष्यत्वं च। अत्र भेदे सति इत्युक्तम्। नाम राजा अन्यः, पुरुषः अन्यः, गुरोः शिष्यः इत्यत्र गुरुः अन्यः, शिष्यः अन्यः, सीतायाः पतिः, सीता अन्या, पतिः अन्यः। अनया रीत्या उभयोः भेदः अस्ति। भेदे सति विशेषणविशेष्यभावस्य अनियततया, नाम राज्ञः पुरुषः इत्युक्ते राज्ञः अप्राधान्यं पुरुषस्य प्राधान्यं। किन्तु नाम राजा विशेषणं भवति, पुरुषः विशेषः भवति। विपरीततया अपि वक्तुं शक्यते। पुरुषस्य राजा, तदानीं पुरुषस्य विशेषणत्वं राज्ञः विशेष्यत्वम्। अतः विशेषणविशेषभावस्य अनियततया विवक्षितस्य स्वस्वामिभावं विना संबन्धे सति एकस्य विशेषणत्वम् अन्यस्य विशेष्यत्वं च इति। अत्र भेदे सति इत्युक्तम्। एवं कथनेन राज्ञः पुरुषः, सीतायाः पतिः, गुरोः शिष्यः इत्येवमादिशितं भवति। नीलम् उत्पलम् इत्यत्र अत्रापि यद्यपि विशेषणविशेषभावः अस्त्येव, किन्तु अत्र विशेषणविशेषभावः यः वर्तते नियतः। नीलम् उत्पलम्, अतः अत्र भेदः नास्ति। उत्पले एव नीलत्वम्। अत्र यथा राजा अन्यः, पुरुषः अन्यः, एवं सीता अन्या, रामः अन्यः इति वर्तते, तद्वत् नीलोत्पलं पश्येत् नीलम् उत्पलम् इति नास्ति। यदुत्पलं तदेव नीलं, भेदः नास्ति। तदाकाङ्क्षितत्वात्, नाम विशेषणगत अनियामकसम्बन्धस्य अपेक्षितत्वात् तत्र विशेषणे उद्भूततया इत्युक्तम्। उद्भूततया नाम स्पष्टतया सम्बन्धः प्रतीयते। अतः विशेषणवाचकादेव, नाम राजशब्दादेव षष्ठीविभक्तिः प्रवर्तते, न तु विशेष्यवाचकात् पुरुषपदात्। विशेष्ये पुरुषादौ तु विशेष्यतानियामकसम्बन्धाकाङ्क्षा नास्ति। द्विष्ठोऽपि, नाम इत्युक्ते उभयनिष्ठोऽपि परार्थत्वात् प्रधानं प्रति विशेषणत्वात् गुणेषु, नाम अप्रधानेषु अर्थेषु व्यतिरिच्यते, उद्भूततया प्रकाशते। अतः तत्रैव षष्ठी, नाम विशेषणवाचकादेव षष्ठी, न तु प्रधाने। तदेव उक्तं यथा तत्राभिधीयमानश्च प्रधानेऽप्युपयुज्यते। तत्र इत्युक्ते विशेषणे अभिधीयमानः सम्बन्धः प्रधाने इत्युक्ते पुरुषेऽपि उपयुज्यते इत्येवरीत्या भर्तृहरिणा उक्तम्। अनया रीत्या अस्मिन् पाठे नैयायिकादीनां मते संयोगस्य सम्बन्धत्वं यदुक्तं तस्य संयोगस्य सम्बन्धत्वं निराकृतं कथं तदस्यास्त्यस्मिन्निति मतुपितसूत्रभाष्य प्रामाण्येन। तदनन्तरं षष्ठ्यर्थः सांसर्गिकविषयतया एव भासते इत्यंशः षष्ठीशेषेति सूत्रभाष्य प्रामाण्येन निरूपितः। ततः परं राज्ञः पुरुषः इत्यत्र विशेषणवाचकात् राजशब्दात् यथा षष्ठीविभक्तिः प्रवर्तते, एवं विशेष्यवाचकात् पुरुषशब्दादपि षष्ठी कुतो न प्रवर्तते इति शङ्का। तस्याः शङ्कायाः निवारणं भर्तृहरिणा कृतमिति
तत्र भर्तृहरेः कारिकायाः दिष्टोप्यसौ परार्थत्वात्यादि कारिकायाः नागेशमतरीत्या विवरणम् इत्येवमाद्याः अंशाः अस्मिन् पाठे विचारिताः इति शम्।